ततो युद्धा परिश्रान्तं समरे चिन्तया रावणं चागृतो दृष्ट्वा युद्धाया समुपस्थितं दैवतैश्च समागम्या दृष्टुमा रणं। उपागम्या ब्रवित्रामम् अगस्त्यो भगवान् ऋषिः राम महाबाहो शृणु सनातनम् येन सर्वा समरे विजयिष्यसि आदित्या हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्दनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्वाविवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेशा तेजस्वी रश्मिभावना एष देवासुरगणान् लोकान् पाति गमस्तिभिः ये ब्रह्मा च विष्णुश्च शिवस्कन्दा दनदा कालो यमः सोमो यपावतिः पितरो वसवः साद्या मरुतो मनुः वायुर्वह्नि प्रजाप्राणा ऋतुकर्ता प्रभाकरा आदित्यसविता सूर्या गपूषा गभस्तिमान् सुवर्णसदृशो वा हिरण्यरेतादिवाकरा हरिदर्श्वा सहस्रार्ची सप्तसप्तिर्मरीचिमा तिमिरोन्मतनाशम्भुः त्वष्टा मार्ताण्डकों शुमान् हिरण्यगर्भाशिशिरा तपनो भास्करो रविः अग्निगर्भोदिते पुत्रा शङ्काशिशिरनाशना व्योमनातास्तमो वेदी ऋग्यजुषामपारका गणारुष्टिरपामिद्रा विन्द्यवीतिप्लवङ्गमः आतापि मण्डली मृत्यु पिङ्गळा सर्वतापना कविर्विश्वो महातेजा रक्तसर्वा भवोद्भवः अधिपो अधिपोविश्वभावना तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यवाय नमो नमः नमो नमः सहस्रांशु आदित्याय नमो नमः नम उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मा प्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राया वपुषे नमः तमोज्ञायहिमज्ञाया शत्रुज्ञायमितात्मने कृतज्ञज्ञाया देवाय ज्योतिषां पतये नमः तत्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमो विनिज्ञाय रवये लोकसाक्षिणे नाशयत्येष वै तदेवा सृजति प्रभुः पायतेषा तपत्तेषा वर्षतेषा गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठिता एष ये च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवैश्च वा क्रतानां फलमेव च यानि कृत्यानि लोकेषु सर्व एषा गविप्रभुः येन मापत्सु कृत्येषु कान्तारेषु वयेषु च कीर्तयन् पुरुषा कश्चिन्ना वशीदती राघवा पूजयस्वैनमेकाग्रा देवदेवं जगत्पतिम्, एतत् त्रिगुणितं ज्वप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदा गत्यो जगमाचायतागतम् एतत् महातेजा नष्टशोको भवत्तदा धारयामा च सुप्रीता प्रेक्षजत्वातु आदित्यम् प्रेक्ष्य तु परमं हर्षमवाप्तवा चम्या शुचिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमा सर्वयत्नेन महता वदे तस्य ध्रुतो भवदन्निरीक्षरा परमं प्रहुष्यमाणा निशिचरपती संक्षयं विदित्वा सुरगणा मध्यगतो वचस्वरेति